इयं आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा प्रथमं मुख्याः वार्ताः प्रधानमंत्री नरेन्द्र मोदी नवदिल्ल्यां वित्त अथ निगम विषयक मन्त्रालयानाम् आदर्श सप्ताह समारोहस्य उद्घाटनम् अकरोत् तेन उक्तं भारतं एकविंशति शताब्द्यां जन केन्द्रित शासनस्य दृष्टिकोणेन सह वर्धमानम् अस्ति राष्ट्रपतिः रामनाथ कोविन्दः अद्य राष्ट्रपति भवने आगन्तुक सम्मेलनं द्वाविंशत्युत्तर द्विसहस्रं सम्बोधयिष्यति अपि च वित्त निगमित कार्यमंत्री निर्मला सीतारामनः आजादी का अमृत महोत्सवस्य आइकॉनिक इति आख्य सप्ताहावसरे स्वीयं मन्त्रालयस्य आइकॉनिक दिवस समारोहं अद्य नवदिल्ल्यां शुभारम्भं करिष्यति प्रियाः श्रोतारः देशे कोविड महामारी संकटम् इदानीम् अपि पूर्णतो न दूरीभूतम् भवन्तः प्रार्थ्यन्ते यत् कोविड सूची औषधम् अवश्यमेव स्वीकुर्वन्तु अनवधानतां नैव आचरन्तु सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु मुखनासिकावरकं धारयन्तु दैहिक दूरतां पालयन्तु हस्तौ पादौ च यथा समयं प्रक्षालयन्तु औषधमपि सावधानता अपि इदानीं वार्ताः विस्तरेण प्रधानमंत्री श्री नरेन्द्र मोदी नवदिल्ल्यां वित्त अथ निगम विषयक मन्त्रालयानाम् आदर्श सप्ताह समारोहस्य उद्घाटनम् अकरोत् सः उक्तवान् जन कल्याण आधारितं सुशासनं शासनं च तस्य प्रशासनस्य विशेषता अस्ति श्री मोदी उक्तवान् यत् भारतेन विगतेभ्यः अष्टवर्षेभ्यः प्रतिदिनम् एकः नूतनः पदक्षेपः नूतन कार्याय समुत्थापितः सः योजितवान् यत् प्रशासनं देशस्य विकासाय निर्धनानां सशक्तीकरणाय च द्रुततया कार्यं कुरुते प्रधानमंत्री उक्तवान् यत् कोरोना काले अशीति कोटि अधिकाः जनेभ्यः निःशुल्कतया खाद्यान्न वितरणं कृत्वा जनाः बुभुक्षा भयात् बहिः निस्सारिताः देशः प्राक्तनैः प्रशासन केन्द्रितैः प्रशासनैः भूरिशः हानिम् अवहत् राष्ट्रपतिः रामनाथ कोविन्दः अद्य राष्ट्रपति भवने आगन्तुक सम्मेलनं द्वाविंशत्युत्तर द्विसहस्रं सम्बोधयिष्यति असौ तत्र अनुसन्धान प्रविधि विकास क्षेत्रे आगन्तुक पुरस्कारेण विंशत्युत्तर द्विसहस्रेण प्रस्तोष्यति वित्त निगमित कार्यमंत्री निर्मला सीतारामनः आजादी का अमृत महोत्सवस्य आइकॉनिक इति आख्य सप्ताहावसरे स्वीयं मन्त्रालयस्य आइकॉनिक दिवस समारोहं अद्य नवदिल्ल्यां शुभारम्भं करिष्यति अस्मिन् आयोजने विभिन्नाः उद्योग विशेषज्ञाः उपभोक्तारः निवेशकाश्च नियामक विशेषज्ञाः निगमित जगतः प्रतिनिधयः अन्ये हितधारकाः सम्मिलिताः भविष्यन्ति प्रशासनं देशं विकासस्य नवीनतां प्रति नेतुम् उद्देश्येन गत अष्टवर्षेषु आधारभूत क्षेत्रे अभूतपूर्वं निवेशं कृतवत् वर्षे चतुर्दशोत्तर द्विसहस्रतमे ख्रिष्टाब्दे प्रधानमंत्री नरेन्द्र मोदी सत्तायाम् आगमने सति आधारभूत निर्माणं सुदृढं कर्तुं बलं प्रदत्तवत् मोदी प्रशासनेन पूर्वोत्तर राज्यानि जम्मू कश्मीर लद्दाख सदृशानि सुदूराणि क्षेत्राणि विशेषरूपेण ध्यातानि येन विकासस्य लाभः देशस्य प्रत्येकं क्षेत्रे भवेत् राष्ट्रव्यापी सूची औषधि अभिकरण अभियानान्तर्गतं सम्पूर्णे राष्ट्रे साम्प्रतं यावत् द्वादश लक्षाधिक चतुर्नवति अधिक एकशत कोटि अधिक संख्याकाः सूची औषध प्रापणयोग्याः जनाः सूची औषधं गृहीतवन्तः इति